यस्मिन्नेतद्विभातं यत इदमभवद्येन चेदम् य एतद्योऽस्मादुत्तीर्णरूपः खलु सकलमिदं भासितं यस्य भासा यो वाचां दूरदूरे पुनरपि मनसां यस्य देवा मुनीन्द्राः नो वेद्योस्तत्स्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते जन्मातो कर्म नाम स्फुटमिह गुणदोषाधिकं वा न यस्मिन् लोकानामूतये यः स्वयमनुभजते तानि मायानुसारी बिभ्रच्छक्तिररूपोऽपि च बहुतररूपोऽवभात्यद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते नोतीर्यञ्चं न मत्यं न च सुरमसुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्म जातिं गुणमपि सजसद्वापि ते रूपमाहुः श्रेष्ठं यस्यानिषेधे सति निगमशतैर्लक्षणावृत्तितस्तत् कृच्छ्रेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते मायायां बिम्बितस्त्वं सृजसि महदहङ्कारतन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैरपि सकलजगत्स्वप्नसङ्कल्पकल्पम् भूयः संवृत्य सर्वं कमथैव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि मितिमिरो भासि तस्मै नमस्ते शब्दब्रह्मेति कर्मेत्यनुरिति भगवन् काल इत्यालपन्ति स्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानं वेदान्ते यत्तु गीतं पुरुषपरचिदात्माभिदं तत्तु तत्त्वं प्रेक्षामात्रेण मूला प्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते सत्त्वेनासत्तया वा न च खलु सदसत्त्वेन निर्व्याच्य रूप धत्तेया सावविद्या गुणपणिमतिवद्विश्वदृश्यावभासं विद्यात्वं सैव यात्रा श्रुतिवचनलवैर्यत्कृपा चन्दलाभे संसारारण्यसद्यः त्रुटन परशुतामेति तस्मै नमस्ते भूषासु स्वर्णवद्वा जगति घटशरावारिके मृत्तिकाव तत्त्वे सञ्चिन्त्यमाने स्फुरति तदधुनाप्यद्वितीयं वपुस्ते स्वप्नद्रष्टुप्रबोधे तिमिरलयविदौ दीनरज्जोषयद्वत् विद्यालाभे तथैव स्फुटमपि विकसे कृष्ण तस्मै नमस्ते यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्तथान्ये यद्भीता पङ्कजाद्याः पुनरुचितबलिना हरन्तेनु कालं येनैवारोपितौ प्राङ् निजपदमपि ते चावितारस्य पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कुर्मः प्रणामम् त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्रक्षरस्यैकवाच्यं त्रिशानामैक्यरूपं त्रिभिरपि निगमैर्गीयमानस्वरूपं तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं त्रैकाले भेदहीनं
श्रीविरहमनिशं योगभेदैर्भजे स्वां सत्यं शुद्धं विबुद्धं जयति तव वपो नित्यमुक्तं निरीहम् निर्द्वन्द्वं निर्विकारं निखिलगुणगणव्यञ्जनाधारभूतं निर्मूलं निर्मलं तन्निरवधि महिमोल्लासि निर्लीनमन्तः निस्सङ्गानां मुनीनां निरुपमपरमानन्दसान्द्रप्रकाशं दूर्वारं द्वादशारं त्रिशतपरिमिलषष्टिपर्वाभिवीतं सम्भ्राम्यत्क्रूरवेगं क्षणमनुजगदाच्छिद्यसन्धावमानं चक्रन्ते कालरूपं व्यतयतु न तु मां त्वत्पदैकावलम्बं विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वमयोघात् विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वमयोघात्।